इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचको निक्षितः शास्त्री। ह्यः राष्ट्रपति भवने एकस्मिन् नागरिक अलंकरण समारोहे राष्ट्रपतिना पद्म पुरस्काराः प्रदत्ताः। राष्ट्रपति द्रौपदी मुर्मू वर्या प्राक्तनम् उपराष्ट्रपतिम् एम वेंकैया नायडूं भरतनाट्यम् नृत्यविधायाः नृत्यांगनां डॉ पद्मा सुब्रह्मण्यम् इत्येतां च पद्मविभूषण सम्मानेन सम्मानितवती। विन्ध्येश्वर पाठकाय पद्मविभूषण सम्मानं मरणोपरान्तं प्रदत्तम्। अभिनेता मिथुन चक्रवर्ती, गायिका उषा उत्थुप इत्येते च पद्मभूषण पुरस्कारद्वारा सम्मानिते। अन्येषु च पद्म पुरस्कारावाप्तेषु सुविदिताः सन्ति समाजसेविनः डॉ सीताराम जिन्दलः, हृदयरोग विशेषज्ञः डॉ तेजस मधुसूदनः, प्राक्तनः उत्तरप्रदेशस्य राज्यपालः रामनाईक महोदय प्रभृतयः। पद्म पुरस्काराः देशस्य सर्वोच्च नागरिक सम्मानेषु वर्तन्ते। एते पुरस्काराः पद्मविभूषण, पद्मभूषण, पद्मश्रीश्च त्रिषु श्रेणीषु विभक्ताः सन्ति। उत्तरप्रदेशे नैर्वाचनिक प्रचाराभियानं द्रुततां भजते। यत्र सर्वेषां राजनैतिक दलानां शीर्षनेतारः नैर्वाचनिक सभाः, पथ प्रदर्शनादिभिः सह प्रतिगृहं गत्वा च प्रचारं कुर्वन्तः सन्ति। भाजपेति दलस्य वरिष्ठ नेता प्रधानमन्त्री च श्रीनरेन्द्रमोदी उत्तरप्रदेशस्य अलीगढ़ जनपदे एकां राजनैतिक जनसभां सम्बोधितवान्। सः कांग्रेस दलेन सहितं तस्य सहयोगिदलानां च आलोचनां कुर्वन् उक्तवान् यत् एते कम्युनिस्ट विचार संवलिताः सन्ति। स्वस्य घोषणापत्रानुसारम् एते जनानां सम्पदां सर्वेक्षणं कर्तुम् इच्छन्ति, यत्र ते पैतृक सम्पत्तिम् अपि न त्यक्ष्यन्ति। प्रधानमन्त्रिणा कांग्रेस सदस्योपरि कठोर प्रहारं कुर्वता प्रोक्तं यत् एते तस्य वामविचारस्य समर्थनं कुर्वन्तः सन्ति, यस्य विचारेण विश्वस्य नैके देशाः विपन्नाः भ्रष्टाश्च सन्ति। प्रदेशस्य मुख्यमन्त्री योगी आदित्यनाथः अपि अलीगढ़ नैर्वाचनिक सम्मर्देषु प्रतिभागिताम् अकरोत्। तत्रैव बहवः विपक्षदलीयाः नेतारः अपि प्रचाराभियाने संलग्नाः सन्ति। बसपेति दलप्रमुखया मायावत्या ह्यः बुलन्दशहर जनपदे एका राजनैतिक जनसभा सम्बोधिता, यत्र च तया भाजपेति दलस्योपरि वाक्प्रहारोऽपि विहितः। रक्षामन्त्री राजनाथ सिंहः सुरक्षास्थितेः प्रत्यक्ष निरीक्षणाय ह्यः विश्वस्य सर्वाति उन्नततमं युद्धक्षेत्रं सियाचीन इत्यत्र अगच्छत्। तत्र तेन विषम ऋतौ कठिनक्षेत्रीय परिस्थितिषु च सेवालग्नैः सैनिकैः सह संवादो विहितः। सः सैनिकान् सम्बोधयन् उक्तवान् यत् विषम परिस्थितौ वीरतया दृढसंकल्पेन सह च मातृभूम्याः रक्षायै कृत योगदानं प्रशंसनीयमस्ति। तेनोक्तं यत् राष्ट्रं सशस्त्र बलानां सैनिकानां सदैव ऋणं धत्ते, यतो हि तेषां बलिदान बलादेव जनसामान्याः सुरक्षितत्वम् अनुभवन्ति। सियाचीन क्षेत्रं भारतस्य सम्प्रभुतायाः दृढसंकल्पस्य च प्रतीकभूतमस्ति इति ब्रुवता रक्षामन्त्रिणा प्रोक्तं यत् सियाचीन क्षेत्रं साहस धैर्य दृढसंकल्पानां च राजधानी अस्ति। अरुणाचल प्रदेशस्य 4 विधानसभा क्षेत्राणां 8 मतदान केन्द्रेषु बुधवासरे पुनर्मतदानं भविष्यति। भारत निर्वाचनायोगेन 19 दिनांके कृत मतदानं शून्यत्वेन घोषितमस्ति। राष्ट्रपति पदासीना श्रीमती द्रौपदी मुर्मु अद्य प्रभृति उत्तराखण्डस्य 2 दिवसीय यात्रायां भविष्यति। सा तत्र एम्स ऋषिकेशस्य दीक्षान्त समारोहे मुख्यातिथिपदं स्वीकरिष्यति। तथा च यात्रावधौ सा गंगाय आरात्र्याम् अपि उपस्थिता भविष्यति। आईपीएल क्रिकेट प्रतियोगितायां गतरात्रौ राजस्थान रॉयल्स दलेन मुम्बई इंडियन्स दलं 9-0 पराजितम्। अद्य सायं एमए चिदम्बरम क्रीडाङ्गणे चेन्नई सुपर किंग्स दलं लखनऊ सुपर जायंट्स दलेन समं क्रीडिष्यति। इति वार्ताः।